ॐ तव तीरे मणिकर्णिके हरिहरो सायुज्यमुक्तिप्रदौ वारन्तो कुरुतः परस्परमुभो गन्तोः प्रयाणोत्सवे मद्रूपो मनुजोऽयमस्तु हरिणां प्रोक्तः शिवः सक्षणात् तन्मध्यात् भृगुलाञ्छनो गरुडगः पीताम्बरो निर्गतः इन्द्राद्यास्त्रिदशाः पतन्ति नियतं योगक्षये ये पुनः जायन्ते मनुजास्ततोऽपि पशवः कीटाः पतङ्गादयः ये मादर्मणिकर्णिके तव जले मज्जन्ति निष्कल्मषाः सायुज्येऽपि किरीटकौस्तु भदरा नारायणास्युर्नराः काशीधन्यमता विमुक्तनगरी सालङ्कृता गङ्गया तत्रेयं मणिकर्णिका सुखकरी मुक्तिर्हितकिङ्करी स्वर्लोकस्तुलितः सहैव विभुतैः काश्यासमं ब्रह्मणा काशीक्षोणितले स्थिता गुरुतरा सर्गो लघुत्वं गतः गङ्गातीरमनुत्तमं हि सकलं तत्रापि काश्युत्तमा तस्यां सा मणिकर्णिकोत्तमता यत्रेश्वरो मुक्तिदगा देवानामपि दुर्लभं स्थलमिदं पापोगनाशक्षमं पूर्वोपार्जितपुण्यपुञ्जगमकं पुण्यैर्जनैर्प्राप्यते दुःखाम्बोधिगतो हि जन्तुनिवहस्तेषां कथं निष्कृतिः ज्ञात्वा तद्धि विरिञ्चिना विरचिता वाराणसी शर्मदा लोकाः स्वर्गसुखास्ततोऽपि लघवो भोगान्तपातप्रदा काशीमुक्तिपुरी सदाशिवकरी धर्मार्थ मोक्षप्रदा एको वेणुधरो धराधरश्रीवत्सभूषाधरः येऽप्येकः किल शङ्करो विषधरो गङ्गाधरो माधवः ये मादर्मणिकर्णिके तव जले मज्जन्ति ते मानवाः रुद्रावाहरयो भवन्ति बहवस्तेषां बहुत्वं कथं तत्तीरे मरणं तु मङ्गलकरं देवैरपि श्लाघ्यते शक्रस्तं मनुजं सहस्रयैनैर्द्रष्टुं सदा तत्परः आयान्तं सविता सहस्रकिरणैः प्रत्युद्गतो भूस्तदा पुण्योऽसौ वृषगोधवा गरुडगः किं मन्दिरं यास्यति मध्याह्ने मणिकर्णिकाम् स्नपजनं पुण्यं न वक्तुं क्षमः स्वीयैः दशतैश्चतुर्मुखधरो वेदार्थदीक्षा गुरुः योगाभ्यासफलेन चन्द्रशिखरस्तत्पुण्यपारङ्गतः त्वत्तीरे प्रकरोति सुप्तपुरुषं नारायणं वा शिवं
कृच्छ्रैः कोटिशतैः स्वपापनिधनं यच्चाश्वमेधैः फलम् तत्सर्वे मणिकर्णिका स्नानपनजे पुण्ये प्रविष्टं भवेत् स्नात्वा स्तोत्रमिदं नरः पठति चेत् संसारपतो निधिं तीर्त्वा पल्वलवत् प्रयाति सदनं तेजोमयं ब्रह्मणगा इति श्रीमणिकर्णिकाष्टकं सम्पूर्णम्।